श्री विष्णुपुराणम् अंशम् अध्यायम् आर् वर्णाश्रम पडैपु आहार पडैपु भूमियै प्रीत नारायणं नमस्कृत्य नरं शैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुधीरये कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः श्रीमैत्रेय उवाच अर्वाक् श्रोतास्तु कपितो भवता यस्तु मानुषः ब्रह्मन् विस्तरतो ब्रूहि ब्रह्मा तम् असृजत् यथा यथा यक् गुणां छ प्रजापतीः यश्च तेषां स्मृतं कर्म विप्राधिनां तदुच्छ्यतां प्रजापती बदला महामुने अ쁘ேன वरपाड वेदम इत्य श्री पराशरवच सत्याभित्यायिन पूर्वं सिश्रुक्षोर् ब्रह्मलो जगते अजायन्त द्विजश्रेष्ठ

ब्रह्मणा क्षत्रिया वैश्याः शुद्राश्च द्विजसत्तमोश्च समुद्गताः यज्ञनिष्पत्तये सर्वं येतत् ब्रह्मा चकारवै चातुर्वर्ण्यं महाभाघसाधनमुत्तमम् यज्ञैराप्यायिता देवा वृष्ट्युत् सर्खेन वैप्रजाः आप्याययन्ते धर्मज्ञ यज्ञा कल्याणहेतवः निष्पाद्यन्ते नरैस्तैस्तु स्वधर्मापिर्ततैः सदा विशुद्धा चरणोभेतैः सद्विरसंमार्गगामिभिः स्वर्गभवर्गौ बर्खा मानुष्यत् प्राप्नुवन्ति यच्चापि रुचितं स्थानं प्रजास्ताब्रह्मणा सृष्टाश्चातुर्वर्ण्यव्यवस्थिताः सम्यक् श्रद्धासमाचारथेच्छावासनिरताः सर्वभाता विभजिताः शुद्धान्तःकरणा शुद्धाः कर्मानुष्ठाननिर्मलाः शुद्धे च तासाम् मनसि शुद्धे तत् संस्थिते करौ शुद्धज्ञानम् प्रपश्यन्ति विश्वाख्यम् येन तत्पथम् ततः कालात्मको

ततः सा सहजा जायते रसोल्लासादयश्चान्या सिद्धयोष्टौ भवन्ति क्षीणास्वशेषासु वर्धमाने च पादके द्वन्त्वा विभवद्दुःखास्ता भवन्ति ततः प्रजाः ततो दुर्खाणीदश्चत्र धान्वं पार्थकं औदकम् कृत्रिमचतता दुर्गम् उरकर्पटकातिकम् त्रिघाणिशयतान्यायम् तेषु सीता तफादिपाधानां रशमाय महामथे प्रतिकारं कृत्वा क्षीतादेशता प्रजापुनः वार्तोपायं ततश्चक्र हस्तसिद्धिं च कर्म झाम् रीधयश्चयवाश्चैव भोधूमाश्च नवस्तिलाः प्रियङ्घवो दुधाराश्च ओरदूषा सती नखाः क्षणा सप्तदश स्मृताः इत्येतावोषधीनां तु क्राम्यानां जायते पुणे ओषध्यो यज्ञियाश्चैव ग्राम्यारण्याश्चतुर्दश ब्रीहयः स यवामाशा गोधूमाश्चानवस्तिलाः प्रियङ्गू अष्टमास्तु कुलत्तकाः श्यामाकास्त्वतनीवार चर्तिहा सगवे दुःखाः तथा वेणु यवाप्रोक्तास्तथा मर्कटका मुने ग्राम्यारण्या स्मृता ह्येता ओषध्यस्तु चतुर्दश यज्ञनिष्पत्तये याग्न्या यज्ञस्तथा साम्भेतुरुत्तमः श्च सह यज्ञेन प्रजानां करणम् परम् परावरविदप्राज्ञास्ततो अहन्यहन्यनुष्ठानम् यज्ञानां मुनिसत्तम उपकारकरं पुंसाम् क्रियमानादशान्तितम् येषां तु कालसृष्टोऽसौ पापभिन्दुर्महामुने चेतस्सु ववृधे चक्रोस् तेन यज्ञेषु मानसम् वेदवादांस्तता वेधान् यज्ञकर्मादिकम् च यत् तत्सर्वम् निधयामासु यज्ञव्यासीदकारिणः इदल मुदल्वरि सिल पाडमेतत्तोड बेदहन बेद्यम ततात्मिबन यक्ष्य कर्मा दिगंचयते तत्सर्वं निंदयामा सुध यक्ष्य और पढ़ बेदह तत्सर्वं निंदमाना स्थे यक्ष्य प्यासी इडम मारी बरेगी न तथा व्रतिमार्ग व्युचिति

वर्णानाम् आश्रमाणां च धर्मान् धर्मभृताम्भर लोकांश्च सर्ववर्णानां सम्यक् धर्मानुपालिनाम् प्राजापत्यं ब्राह्मणानां स्मृतं स्थानं क्रियावथाम् स्थानम् ऐन्द्रं क्षत्रियाणां सङ्ग्रामेश्ववर्तिनाम् वैश्यानाम् मारुतं स्थानम्

सप्तर्षीणाम् तु यत् स्थानम् स्मृतम् तत्त्वनौकसाम् प्राजापत्यम् गृहस्थानाम् अमृतम् स्वात्मसन्तोषकारिणा सता ब्रह्म ध्यायिनो योगिनश्च ये तेषाम् तु परमम् स्थानम् यत् तत्पश्यन्ति सूर्यः इदलेय यत् तत्पश्यन्ति ಅದಕ್ಕೆ बगल கெತ್ பை பஷ்யந்தி அப்படிங்கற ஒரு பாடம் ಇದೆ த்பாக்பாணிவத்தந்தி சந்திரசூரியா தயோగ్రహః అధ్యపిన దివర్తంతే వాదసాక్షరచింతకః తామిస్రం అంధతామిస్రం మహారౌరవ రౌనవౌ असिपत्रवनं खोरं कालसूत्रं अभीचिकं विनिंदकानां वेदस्य यक्नभ्याखातकारिनां स्थानं एत्त्समाक्यातं स्वधर्मत्यागिनस्षय इदिश्री विष्न पुराने प्रतम अम्षे शष्टो त्यायकसं पूर्नं सर्पत्रको बिंदनामसं